विष्णुसहस्रनामस्तोत्रं शुक्लाम्बरधरं विष्णुं ससिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्यरदवक्त्राज्या पारिशत्या परस्पतं विघ्नं निघ्नन्ति सततं निष्वक्षीणं तमाश्रयेत् व्या वसी नर सख्ये सपो सुखताधि व्याय विष्णु व्यासूपा विष्णवे नमो वै ब्रह्म निध वासीय नमो नम अभीय शुद्धा निमने सदै सदेप, सदैक सदेप, विष्णव सर्विष्णवें अ स्मणमात्रेण जन्म संसार बंदना विमुच्य नमस्में विष्णवे भ्रभ विष्णवे ओं नमो विष्णवे भ्रभ विष्णवें श्री वैश्यम् वायुनो वाचां श्रुत्या धर्मसशेषेण पावनानि च सर्वशः सर्पशः पुनरेवास्य पुनरेवाश्च युधिष्ठिर युधिष्ठिरो वाचा किमेकं दैवतानां लोकं किं वाप्नेयं परायणं स्तुवन्तश्चमर्थं च प्राप्नयुन्नमानवाशुभं को धर्मस्सर्वधर्माणां भवतः परमो मतः किं जन्मच्युते जन्तु जन्मसंसारबन्धनात् श्रीविष्णोवाचां जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नामसहस्रेण पुरुषसततो तमेव चाया अनिश्चित्यं भक्त्या पुरुषमव्यः ध्यायेस्तवन्नमस्ययजमानश्चतमेव चाम् अनादिनिधनं विष्णुं सर्वलोकं महेश्वरं लोकाध्यक्षं स्तुव निच्यं दुखादिगो भवेत ब्राह्मण्यम सर्वदर्पदम लोकानां केतिवर धनं लोकाराधम लो महत्वतम एष मे सर्वधर्माणां धर्मोऽधिगतमो मतः यद्वृक्षापुण्डरीकाक्ष्यां स्तवैरस्येन्नरासदः परमम्यो महत्तेजो परमम्यो महात्तपः परमम्यो महाब्रह्म परमम्यः परायणं पवित्राणां पवित्रं च मङ्गलानां च मङ्गलं दैवतं देवतानां च भूता भूतानां योऽवयोपतः एतस्सर्वाणि भूतानि भवन्त्यादियुगागमे

अमृतां शुद्भवो बीजं शक्तिर्देवकीनन्दनं त्रिसामाहृदयं तस्याः सान्त्रे विनियुज्यते विष्णुं जिष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदय ध्यानं नमामि पुरुषोत्तमम् अधः पूर्वन्यासः अस्य श्रीविष्णोद्विश् विष्णो दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य विष्... श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवताम् अमृतां शुद्भवो भानुरृतिबीजं देवकीनन्दनसृष्टेति शक्तिः उद्भवो क्षोभणो देव इति परमो मन्त्रः शङ्कवृन्नन्दकी चक्रीतिकीलकं सार्गदन्वा गदादरैच्छेदं हृदाङ्गपाणिरक्षोभ्यैति नेत्रं त्रिसामसाम त्रिसामासामगस्सामेति कवचम् आनन्दपरब्रह्मेति योनिधि ऋतुसुतर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं महाविष्णुप्रीत्यर्थे महाविष्णुसहस्रनामस्तोत्रजपे विनियोगः करण्यासं विश्वं विष्णुं वषट्कारो इत्याङ्गुणाष्टगंभ्याम् अमृतां शुद्भवो भानुरुतितज्जनीभ्यां नमः ब्राह्मण्यो ब्रह्मकृतब्रह्मेतमध्यमाभ्यां नमः सुवर्ण वेन्दिरक्षोभ्यो इति अनामिकाभ्या नमः निमिशो निमिष सग्रिता कनिष्ठ काभ्या नमः रदांग पाणि इति करतल करपृष्ठाभ्या नमः अंगण्या सह सव्रता समukh सूक्ष्म ज्ञानाय हृदयाय नमः सहस्रमूते विश्वात्मा ऐश्वर्याय सिरसे स्वाहा सहस्राची सहस्त्र सह सप्त जीवा सक्ये सिखाय वशट सा साम ग सामेतिलाय कवचा हुम रतांगणीरक्षाभ्योति नेत्र वशौट साध्वा धन्वा गदाधी बीजा अस्त्राट्या फट सुदर्शन इति दिग्बंध पंचपूजा लल पृथ्वी तत्वात्मने गंधम सामर्पयाम हम पुष्पय समर्पय पंच पूजा लल पृथ्वी ऋथ्वीतत्वात्म गंधम आमी हम आकाश आकाशतत्वात्मने पूजे आमी एम वायु तत्वात्मने आमी रम तेजसत्वात्म दीपं दर्शिया वम अमृततत्वात्म नैवेद्यम निवेदयामी संतत्वात्म सरोपचारूजा नमस्को ध्या विरसत सेचिमणिवते मौक्ति माला क्लुप्ता सनस्तफिकक मंडितांगहा शुभ्रैरभ्रैरद्रैपरी विरचित मुक्तूष वर्ष आनंदीन पुनीन पुनियायादरनीलगदाशंक मुकुंदा भूपाद्यना विय असुरनि शिरोरत्नं मुखमपि दहनो यस्य वासो यब्धिः अन्तस्थं यस्य सुरनरकगणो भोगिगन्धर्वदैतिः चित्रं रमर् रं रं मध्यतेघं त्रिभुवनपूषं विष्णुमीसं नमामि सान्ताकारं भुजगसयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं का मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं का योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनादं मेघश्यामं पीतकौसेयवाहं श्रीवश्चाङ्गं कौस्तुभोभासिताङ्गं पुण्योपैतं पुण्डरीकाय दाक्षं विष्णुं वन्दे सर्वोकनाथ नमस्त मस्त मादिभूताय भूपृत अनेक विष्णव प्रभ विष्णवे ओं नमो विष्णवे प्रभ विष्णव सशंखचक्रम सकटकुंडलम सपीतवस्त्र सरसीहेक्षण सहार वृक्षत सहार वृक्षस्थलोभस्तुम नमा विष्णु सिरसा चतुर्भुज झायाँ पारजात हेम सिंहासनोपरी आसीनमंबु श्यामं आयताक्षा ललंकृत चंद्रान चतुर्भां श्रीवश्च्चाकृक्षस रुक्मणी रच्या कृष्णमाश्रेत ओ नमो विष्णव नम ओं नमो काकुेश्वर स्वाम नम